अथ मन्त्रात्मकं श्रीमारुतिस्तोत्रा ॐ नमो भगवते अञ्जनेयाय महाबलाय स्वाहा ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानासनाय स्तु नमो रूपिणे यक्ष राक्षसशार्दूलौ सर्पवृश्चिकभिहृते महाबलाय वीराय चिरंजीविन उद्धते हारिणे वज्रदेहाय चोलङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ वसिने वनवासिने तत्त्वज्ञानसुधासिन्धो निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगण्याय नमो नमः पाहि मारुते लाभदोषि त्वमेवासु राक्षसान्तक यशोजयं च मे देहि शत्रून् नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायस्तु स्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदम्य एवं स्तौतिमारुतिम् हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूलौ सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक यशोजयं च मे देहि शत्रून्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत तस्य सर्वत्र विजयी भवेत। ओम नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धो निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषि त्वमेवासु हनुमनराक्षसान्तक जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूलौ सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल लंधित बले बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धो निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूलौ सर्पवृश्चिकभीहृते महाबलाय वीराय चिरंजीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक यशोजयं च मे देहि शत्रून् नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानासनाय स्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूलौ सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिम् हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमनराक्षसान्तक यशोजयं च मे देहि शत्रून्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय सूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायस्तु नमो मर्कटरूपिणे यक्ष सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोललङ्घितमहाब्धये बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषि त्वमेवासु यसो जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भयाग्नशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौ कंसावलिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्म मृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानासनाय स्तु नमो मर्कटरूपिणे यक्ष राक्षसशार्दूलौ सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय बले बलीनामग्नगन्याय नमो नमः पाहि मारुते लाभदोषि त्वमेवासु हनुमनराक्षसान्तक जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रितानां भयदम्य एवं स्तौतिमारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्